మీ యొక్క ఆచార్యులను గురువులను குலதெய்வத்தனோ பிரார்த்தனை செய்யண்டி. பக்தர்கள் எல்லாருமே தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ, ஸ்மரண பண்ணுங்கோ. உங்களுடைய ஆச்சாரியனை குலதெய்வத்தையே பிரார்த்தனை பண்ணுங்கோ. ஓம் அஸ்மத் குருப்யோ நமஹ, ஓம் அஸ்மத் பரமகுருப்யோ நமஹ, ஓம் அஸ்மத் பரமேஷ்டி குருப்யோ நமஹ, ஓம் அஸ்மத் சர்வகுருப்யோ நமஹ, ஸ்ரீ வாசுதேவாதி குருப்யோ நமஹ. பிரணம்ய சிரசா தேவம் நாராயணமசேஷகம் रमा वक्षोज कस्तूरी पंकमुद्रित वक्षसं श्रियः पतिमहं वंदे श्रीवैकुंठनिकेतनं पंचरात्र प्रवक्तारं आद्यं नारायणं गुरुं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. यस्यद्विरदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नं ति सततं విశ్వక్సేనం తమాశ్రయే. భక్తులందరూ ప్రాణాయామాన్ని ఆచరించండి. భక్తர்கள் எல்லாருமே ప్రాణాయామத்தை பண்ணுங்கோ. సంకల్ప ముద్రలో కూర్చోండి. సంకల్ప ముద్రలో వకాందుకోంగో. మీ యొక్క గోత్రములు, నామధేయ నక్షత్రము, మీ కుటుంబంలోని సభ్యుల యొక్క నామధేయ నక్షత్రము మనసులో ఒకసారి సంకల్పించండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని చేయండి. సంకల్ప విధానం రానివారు అమ్మవారిని స్వామివారిని ప్రార్థన చేయండి. பக்தர்கள் எல்லாருமே உங்களுடைய கோத்திரம், நாமதேய நட்சத்திரம், குடும்பத்தில் எல்லாருடைய நாமதேய நட்சத்திரம் மனசுல ஒரு வாட்டி சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. सर्वेषां भक्तजनानां क्षेमस्थैर्य विजयवीर्य अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनोवाञ्छता फलसिद्ध्यर्थं राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्र शरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु. गोविंदा.
ब्रह्मदेन पुनीमहे भाभ्यान्ति देवसवितः पवित्रेण सवेन सायं ब्रह्म पुनीमहे वैश्वदेवी प्रणति देव्यागात् देवप्पे सर्वो वेदपृष्ठाः यावदन्तस्य धमाद्येषु वयज्ञस्यामपतयोर्हीणां वैश्वानरो रश्मिभिर्मा पुनातो वातप्राणेन शिरोमयो भूः ज्यावा पृथिवीपै सापयोभिर्तावरि यज्ञे मा पुनीतां बृहद्भिः सवितस्तुभिः वरजिष्ठैर्देवमन्वभिः अग्ने दक्षैः पुनाहिमायन देवा पुनता एनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृत अगुण्डसं सर्वगं सपूतमस्नाति सुधितं मातरिस्वना पावमानेर्य अध्येति ऋषिभिः सम्भृत अगुण्डसं तस्मै सरस्वती दुहे क्षीरकं तर्पिर्मधुदकं पावमाने स्वस्येनैः सुदुगाहि पयस्वतीः ऋषिभिः सम्भृतोरसः ब्राह्मणेषु मृदकं हितं पावमानेर्दिशन्तनः इमं लोकमथ अमं कामान् समर्थयन्तनः देवीर्देवैः समाभृताः पावमाने स्वस्येनैः सुदुघाहि घृतश्चितः ऋषिभिः सम्भृतोरसः ब्राह्मणेषु मृदकं हितं तेन देवा पवित्रेण आत्मानं प्रते सदा तेन सहस्रधारेण पावमान्यप्रणन्तु मा प्राजापत्यं पवित्रं ततोऽद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहेन्द्रस्य नीति सह मा पुनातु सोमस्वस्त्यावरुणः समीच्या आयमो राजा आप्रमृणाभिः पुनातु मा जातवेदा मूर्जयन्त्या पुनातु भूर्भुवस्वः तच्छञ्जोरावृणीमहे गातुं जिज्ञाया गातुं यज्ञपतये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुभेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओं शान्तिः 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 दोषोगाय महद्गाय मध्ये आधर्वणस्य हि देवं साभितारं तमस्ति हि यो अन्तःसिन्धौ सूनुः सत्यस्य युवा नमद्रोघवाचं सुसेवं सखा नो देवस्साविता सा आविषदमृता आनुभूरिम् उभे सुस्तुते सुगातावे इन्द्राय सोमा मृत्युजः सुनोता च धावतां स्तोतुर्योवच शृणबद्धवञ्चमे आयं विशन्तीन्द्रभुवयो न वृक्षमन्धासः विरप्सिन् विपृथो ओजिरक्षस्विनीः सुनोता सोमपाप्ने सोममिन्द्राय वज्रिणे युवाजे तेषा नः सपूरुष्टुतः पातन्ना इन्द्रापूषणादिपान्तु मरुताः अपान्नपाच्छिन्धवस्तप्तपातनपातो नो विष्णुहृतद्योः पादान्नो अद्यावा पृथिवी अभिष्टा हे पातु ग्राभा पातु सोमो नो अम्हासः पातो नो देवी सुभगा सरस्वती पात्वग्निस्शिवा अस्य पायवाः पातान्नो देवाश्विना सुभस्पते उषासा नक्तोतना उरिष्यताम् अपान्नपादभिकृते गयश्चिद्देवत्वस्तर्वर्धया सर्वता आतये तुष्टा मेदे विजुम्बज पर्जन्यो ब्रह्माणस्पतिः पुत्रैर्भ्रातृभिरते तन्नपा आतनो दक्षरन्त्रायामाणं सहाः अंशो भगवरोडो मित्रो अर्यमादिदिप्पान्तो मरुताः अपतस्य द्वेषो अगमेदभिकृतो यावयच्छत्रुमन्ति तं धिये समस्विनः प्रावादन्न उरुष्याणा उरुज्वन्न प्रायुच्छन् जो औष्पितर्यावयादच्छुनायाम् उदयेनमुत्तरण्ययाग्ने घृतेन आहुतां समेनं वर्चासास्त्रज प्रजया आजबहुं क्रोधि इन्द्रेवं प्रातरं क्रोधजातानामसद्वसे रायस्फोटेन संश्रोज जीवाता वेजरसे एनयां यस्या कृण्मो हविर्गृहेतमग्ने वर्धया त्वं तस्मै सोमो अधिब्रवदीं च ब्रह्माणस्पतिः यो अस्मान् ब्रह्मणस्पतेः अभिमन्याते सर्वं तण्डन्धयासि मे यामानाय सन्भते यो नः सोमसं सुनो दिष्टं आदिदे एषति पुत्रेणास्तुष्टो अपायते यो नः सोमाभिदासातिसनाभिर्यस्य निश्चाः अपतस्य बलन्तिरमहि वज्योर्वाधत्मना तेना सोमादेति पथा मित्रा भायन्त्यद्रुहाः तेना नो वसा गाहि येना सोमसा हन्त्यासूरान् रन्धया आसिनः
तेन नो अधिवोचताम् येना देवा असुराणामोजां सवृणेध्वम् तेन नः शर्मा यच्छताम् यथा वृक्षल्यपूजा समन्तं पारिषस्वजेम् एवा परिष्वजस्तमां दधामां कामिन्यसो यथा मन्नापागा असाः यथा पर्णप्रपतन् पाक्षौ निहन्ति भूम्याम् एवा निहन्मिते मनो यथा मां कामिन्यसो यथा मन्नापागा असाः यथेमेद्या वा पृथिवी सद्यः पर्येति सूर्याः एवा पर्येमिते मनो यथा मां कामिन्यसो यथा मन्नापागा असाः वाञ्छामे तन्वाहं पादो वाञ्छाक्ष्यो वाञ्छा सख्यो अक्ष्यो षण्यञ्चाक्केशमान्ते कामे एन सुष्यन्तु मम त्वादोषनिस्तृशं कृणोमि हृदयस्तृशं यथा मम कृतावसो मम चित्तमुपायासि यासां नाभिरारेहानं हृदि संवरानं कृतं गावो घृतस्या मातरो मुं संवानयन्तु मे पृथिव्यै श्रोत्राय वनस्पतिभ्योऽग्नयेधिपतये स्वाहा प्राणाय अन्तरिक्षाय वयोभ्यो वायवेधिपतये स्वाहा दिवे चक्षुषे नक्षत्रेभ्यः सूर्यायाधिपतये स्वाहा समेमस्वत्थ आरूढस्तत्रापं सुवानं कृतं तद्वै पुत्रस्य वेदानं तत्स्त्रीत्वा भारामसि पुंसि वैरेतो भवति तत्स्त्रियामनुशिच्यते तद्वै पुत्रस्य वेदानं तत्प्रजापातिरब्रवीत् प्रजापातिरणो मतस्यनि बाल्याचीक्लुपतु त्रैषोऽयमन्यत्र दधत्पुमां समुदधदिह परिज्ञामि वसूर्यो हि एनां जनीमागमम् रात्रि जगादिवाण्यद्धंसात्तेन आदेवारये विषं मध्वा आवृञ्जेन हत्याः पर्वता गिरजो मधुपरुष्णीशिवा आलासमास्ते अस्तुचं हृदे नमो देववधेभ्यो नमो राजवधेभ्यः अधो ये विस्याणां वधास्तेभ्यो मृत्यो नमोऽस्तु ते नमस्ते अधिवाकाय परावाकाय ते नमः सुमत्ये मृत्यो ते नमो दुर्मत्येता इदं नमः नमस्ते यातधानेभ्यो नमस्ते भेषजेभ्यः नमस्ते मृत्यो मूलेभ्यो ब्राह्मणेभ्यः इदं नमः अस्थिस्रं पारुस्रं हृदयामयं बलासं सर्वं नाशयाङ्गे स्थायश्च पर्वासु निर्बलासं बलासिनाः क्षिणोमि मुष्करं जाथां क्षिणद्यस्य बन्धानं मूलामुर्वार्वा एव निर्बालासेत प्रपाता सङ्गस्य सुको जाथाम् अथो इटा इव हायनोपद्राक्यवीरः उत्तमो अस्योटाधीनां तवा वृक्षा उपस्तजाः उपस्थिरस्तु सोः अस्माकं जो अस्माौ अभिदासाति सबन्धुश्च सा बन्धुश्च जो अस्माौ अभिदासाति तेषां सबन्धुश्च सा बन्धुश्च यो अस्माौ अभिदासाति तेषां सा वृक्षाणामिवाहं भूयासमुत्तमः तलासा वृक्षाणामिवाहं भूयासमुत्तमः आबायो अनाबयो रसस्त उग्र आबयो आते एकरम्भमत्मते विहक्षो नामाते पिता मदावाते नामाते मातां सहेनत्वमासयस्तमात्मा नमालयेत् बभ्रुश्च बभ्रुकर्णश्चापे हिनिरालाम् अलसाला आसपूर्वा आशिलाञ्च आलास्तुत्ताराम् नीलागलसाला यथेयं पृथिवी मही भूतानां गर्भमादधेम् एवाते एध्रेतां गर्भो अनुसूतं सवेतवे यथेयं पृथिवी मही दाधारे मान् वनस्पतेन एवाते एध्रेतां गर्भो अनुसूतं सवेतवे यथेयं पृथिवी मही दाधार पर्वतान् गिरीन् एवाते एध्रेतां गर्भो अनुसूतं सवेतवे यथेयं पृथिवी मही दाधार विष्ठितं जगात् एवाते एधेतां गर्भो अनुसूतं सवेतवे ईर्ष्यायाध्राजं प्रथमां प्राथमस्य उदाकाराम् अग्निं हृदय्यां स्वगन्धन्ते निर्वापयामसे यथा भूमिर्मृतमानामृतान् मृतमानस्तरां यथोतमृषोपना एवेर्षोर्मृतं मनाः अधो यत्ते हृदयस्ततं मानस्कं पाथयिष्णकम् ततस्त ईर्ष्यां मञ्चामिनिरोष्मानन्दृते एरिवाम् पुणन्तो मा देव जना पुणन्तु मनावो धिया पुणन्तु विश्वा भूतानुपवामानः पुनातु माम् पवामानः मा कृत्वे दक्षाय जीवसे अधो अरिष्टता आतये उभाभ्यां देवसवितः पवित्रेण सवेना च अस्मान् पुनेः जक्षाते
अग्नेरेवात्सदः एत सुष्मणा उतेव मत्तो विलपन्नपायते अन्यमस्मदिक्षदृकन्तेदं व्रतस्तपर्वधाय नमो अस्तु तक्मने नमो रुद्राय नमो अस्तु तक्मने नमो राज्ञे वरुणाय त्विषीमते नमो दिवे नमः पृथिव्यै नमः ओषाधेभ्यः अयं जो आभिजोष इष्टर्विश्वा रूपाणि हरेता कृणोति तस्मै एते ऋणाय बभ्रवे नमः कृणोमि वन्याय तक्मने इमायास्तिस्रपृथिवीस्तासां भूमिरुत्तमां तासामधित्वचो अहं भेषजं तमोजग्रभं श्रेष्ठामधिभेषजानां वसिष्ठं वीरोधानां सोमो भगाय वयामे एषु देवेषु वरुणो यथा रेवातिरणा दृढस्थिरासवस्थिता सधाम् उदस्थके सद्ब्रह्माणि रथो हकेशवर्धानीः कृष्णं यानं हनायस्तु पर्णा अपोवसा नादवमुत्पातन्ते त आवावृत्रं तदा नादतस्यादद्घृतेन पृथिवीं यो ऊदुः पयस्वदे कृणधाप ओटाधे शिवा इदे जाथा मरुतो ऋक्मवक्षसः ऊर्जञ्च तत्रासमदञ्जापिन्वत यत्र नरो मरुतश्चञ्चथा मधु उदप्रुतो मरुतस्तां ईयत्तवृष्टिर्या विश्वा निवतस्पृणाते ये जातिग्लः कन्ये एव तुन्नैरं तुन्धानापत्ये एव जायां ससृषेस्ततपसो दिवानक्तञ्च ससृषीः वरेण्यकृतरहमपो देवीरपःपजे ओता आपकर्मण्या मुञ्चन्तप्रणीतये सद्य कृण्वन्त्वेतावे देवस्याच विदुस्तवे कर्मा कृण्वन्तु मानुषाः सन्नो भवन्तप ओषाधे शिवाः इमवात प्रस्रावन्ति सिन्धौ समः सङ्गमः आपो हपश्चन्दद्देवीर्ददन् हृद्योतभेदजम् यन्मे अक्षोरादिद्योतपार्श्वो प्रपादोश्चेत् आपस्तत्सर्वं निष्कारन् भिषजाम् सुभेदत्तमाः सिन्धोपत्ने सिन्धूराग्ने सर्वजानद्याः स्तन दत्तनस्तस्याभेदजं तेन आपो भुरजामहे पञ्चाशया पञ्चाशत्या संयन्ति मन्याभिस्तस्ताः सर्वा नश्यन्तु वाका आपतितामिव सप्ततयास्तप्ततिश्च संयन्ति ग्रैव्याभिम् इतस्ताः सर्वा नश्यन्तु वाका आपतितामिव नवाचयानावतिश्च संयन्ति स्कन्ध्या अभिम् इतस्ताः सर्वा नश्यन्तु वाका आपतितामिव अवामापाप्मन्त्रजवसे सन्प्रोणयासिनः आमा भद्रश्च लोके पापन्धेत्य विकृतं यो न पाप्मन्नजः आशितमुत्वाजहिमो वयं पठामनो यावर्तानेन्यं पाप्मानोपद्यताम् अन्यत्रास्मन्निच्छतसहस्राक्षो अवर्चः यन्वेदामदमृच्छत यमद्विष्णुस्तमिज्जाहि देवा कपोता इषितो यदिच्छन्दूतो निरुत्य इदमा जगाम तस्मा अर्चाम कृणवा मनुष्योतं तन्नो अस्तु द्विपदे सञ्चतुष्पदे शिवकपोता इषितो नो अस्तनगाधे एव शकुनो गृहन्नाः अग्निर्ह विप्रो जुषतां हविर्नपरे हेति पक्षिणे नो वृणक्तु हेति पक्षिणे रदाभात्यस्मानास्त्रे पदं गृणुते अग्निधाने शिवो गोभ्य उदपुरुषेभ्यो रोऽस्तु मानो देवा इह हिंसेत् कपोताः अर्चाकपोतन्नोदप्रणोदमिषं वदन्तपरिगान्नायामः सल्लभयं तोदिरितापदाने चित्वा न ऊर्जं प्रपादात्पधिष्ठः परिमेऽग्निमर्षद परिमे घामानेजतां देवेत्वकृतस्रवक्क इमाम् आदाधर्षते जप्राधमप्रवतामा सदादा बहुभ्यपन्था मनुपस्पशानः योश्चेते विपदो यश्चतुष्पदस्तस्मै यमाय नमो अस्तु मृत्यवे अमून् हेतिपाततृणीन्येतु यदलोको वदाति मोघमेतत् यद्वा कपोतः पदमग्नौ कृणोति यो ते दूतो निरुद्ध इदमेतो प्राहितो प्रहीतो वा गृहन्नाः कपोतो लोकाभ्यामपादन्तदस्तु अवेरहत्या एदमापापत्यात् सवीरताय इदमासा सद्यात् पराङ्गेव परा आवत परा चेमनो संवदं यथा आयमस्तत्वा गृहे रसं प्रातिचाकाश नाभोगं प्रतिचाकाशाने
देव इमं मधु नासञ्जातं जपं सरस्वत्याम् देव इमं मधु नासञ्जोतं जपं सरस्वत्या मध्ये मणावाचर्कृषुः इन्द्र आसेत् क्षीरापतिश्चतक्रादक्षीणासा आसन् मरुतः सुदानावः यस्ते मदो वकेतो विकेतो जेनाभिहृस्यं पुरुषं कृणोति आरात्मदन्यावनानवृक्षत्वं शामि शतवल्साविरोह बृहत्फलाचेतु भागे वर्षा वृद्धरुता आवरे माते वा पुत्रेभ्यो मृडकेशेभ्यश्च मे आयङ्गौ पृष्णीरक्रमे सादन्मातरं पुनः पितरं च प्रयन् स्वाह अन्तश्चारतिरोचनाश्च प्राणादापानतः यक्षन्महिष स्वाह त्रिंशद्धामा विराजति वाक्पातङ्गो आशिश्रयत् प्रतिवस्तोरहर्जुभिः अन्तर्दावे जोहुतास्वे एतद्यादधानक्षयानं कृतेन आराद्रक्षां सप्ततेन हत्वमग्नेरणो गृहाण उपादेतपासे रुद्रो वो ग्रीवा असारयत्पिता च पृष्ठेर्वोऽपि शृणातु यातु धानाः वीरद्वो विश्वतो वीर्या यमेन समाजीगमतु अभायं मित्रावरुणा विहास्तु नोर्चिषातृणो नदतं प्रतीचाः मा ज्ञातारं मा प्रातिष्ठां वेदन्त मिथो विज्ञान उपायन्तु मृत्युं यस्येदमारजो युजस्तुजे जनावनं स्वाहा इन्द्रस्य रञ्जं बृहत् नादृश आदादृशते दृढाणो दृढतस्य वाह पुरा यथा व्यधिस्रव इन्द्रस्य नादृशेतवाह स नो ददातु तां रयमुरुं पिशङ्गा सन्दृशम् इन्द्रपतिष्ठिविष्टा भोजनेष्वां प्राज्ञये वाचा मेरयमृषभायक्षतीनां तनः परशतद्विषाः यो रक्षां सुरजोर्वत्यग्निस्तिग्मेन शोचिषा तनः परशतद्विषाः यः परस्याः परावतस्थिरो धन्वा आतिरोचाते तनः परशतद्विषाः यो विश्वाभिविपस्यात् भुवानासञ्जपस्यादे तनः परशतद्विषाः यो अस्य पारे रजासः शुक्रो अग्निरजा आयत तनः परशतद्विषाः वैश्वानरो न ऊतय आप्रयात् परावताः अग्निर्नक्षुष्टतेरुपाम् वैश्वानरो न आगामदिवं यज्ञं सजोरुपाम् अग्निरुक्थेष्वंहासु वैश्वानरोऽङ्गीरसां स्तोमा मुक्तं चाक्लपत् ऐषुध्यं नं स्वर्यमत् तथा वा आनं वैश्वानरमृतस्य ज्योतिषस्पतिम् अजस्रं घर्ममीमहे विश्वापति चाक्लपृतो मृत्सोजते वसी यज्ञस्तवया उत्तिरण्ये अग्निपरे धामा सुकामो भूतस्य भव्यस्य सम्राणे को विराजते उपप्रागात् सहस्राक्षो युक्त्वा सपथोरथम् सप्तारामन् विच्छन्ममवृका इवावे मदो गृहम् परेणो वृङ्क्ति सपदहरमग्निरेवादहन्ने सप्तारमत्रा नो जहि दिवो वृक्षमे वाचनेः यो नस्य पातशापतस्य पातो इष्टा नस्य पात् वृक्ष एव विद्युता आहत आमूलादनो सुष्यु यो नस्य पादशापतस्य पातो इष्टा नस्य पात् सुनेपेस्त्रामिवा वक्षामं तं प्रत्यस्यामि मृत्यवे सिंहे व्याघ्र उतया प्रदाकौ तुतेरग्नो ब्राह्मणे दुर्येयाम् इन्द्रञ्जा देवी सुभगा आजजान सा न एतु वर्चासा संवेदान् या हस्तिनि द्वीपिनि या हिरण्ये त्वषेरप्सुकोषया पुरुषेषु इन्द्रञ्जा देवी सुभगा आजजान सा न एतु वर्चासा संविधान दधे अक्षेत्रोषभस्य वाचे वाते पर्जन्ये वरुणस्य सुष्मे इन्द्रञ्जा देवी सुभगा आजजान सा न एतु वर्चासा संविधान राजन्ये दुन्दुभावायाताया मस्वस्य वाचे पुरुषस्य मायौ इन्द्रञ्जा देवी सुभगा आजजान सा न एतु वर्चासा संविधान यशो हविर्वर्धतामिन्द्राजोतं सहस्रावेर्यं सुब्रूतं सहस्कृतं प्रसस्रा नमनो दीर्घाय दक्षासे हविष्मन्तं वर्धत संविधानम् सिंहे व्याघ्र उतया प्रदाकोत्पतिरग्नो ब्राह्मणे दुर्येयाम् इन्द्रञ्जा देवी सुभगा आजजान सा न एतु वर्चासा संविधानम्
या हस्तिनि द्वीपिनि या हिरण्ये त्रिशिरप्सुकोषु या पुरुषेषु इन्द्रं या देवी सुभगा जजान सा न एतु वर्चसा संविधाना दधे अक्षेत्रोषभस्य वाजे वाते पर्जन्ये वरुणस्य सुष्मे इन्द्रं या देवी सुभगा जजान सा न एतु वर्चसा संविधानम् राजन्ये दुन्दुभावायातायामस्तस्य वाजे पुरुषस्य माजो इन्द्रं या देवी सुभगा जजानसान एतुवर्चसा संविधानम् यशो हविर्वर्धतामिन्द्राजूतम् सहस्रावीर्यं दुब्रोतं सहस्कृतं प्रसस्राणमनो दीर्घाय दक्षासे हविष्मन्तं मा वर्धयज्येष्ठता आदये अच्छा आन इन्द्रं यजतं ततोभिर्यशस्तिनं नमसा नाविधेम स नो राष्ट्रमिन्द्राजूतं तस्याते रातौ यशस्याम यशा इन्द्रो यशा अग्निर्यशा सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्तामः अभिनिष्ठामिते मन्युं पार्ष्ण्या प्रपादेन च तथा आवसोनवादेशो ममाच्छित्तमुपायासि अयं दर्भो विमन्यकस्वायचाराणाय च मण्डोर्विमन्यकस्यायं मन्यसमानोच्यते अयं यो भूरि मूलस्थमुद्रमावतिष्ठादे दर्भपृथिव्या उत्थितो मन्युसमान उच्यते विदेहनव्यां चरणं विदे मुख्यान्नयामसे तथा आवसोनवादेशो ममाच्छित्तमुपायासि अस्ताद्योरस्तात् पृथिव्यस्ताद्विश्वामिदं जगात् अस्थिर्वृक्षा ऊर्ध्वस्तप्नास्तिष्ठाद्रोगो अयन्तव शतं जाभे एष जानीते सहस्रं सङ्गातानि च श्रेष्ठामाश्रावभेषजं वसिष्ठं रोगणाचानं रुद्रस्य मूत्रामस्य मृतस्य नाभिः विषाणकानामवा आसपितॄणां मूलादुत्थितावाते कृत नाशानि परोपे एहि मनस्पापकिमसस्तानि संसदि परे एहि नत्वा आकामये वृक्षाम्बनानि सञ्चारगृहेषु गोषो मेमनाः अवसासा निस्सासा यत्पाराशासो पारिमजाग्रातो
यत्स्वपन्ताः अग्निर्विश्वान्यपातिष्कृतान्यदिष्टान्यारे अस्मद्दाधातु यदिन्द्रब्रह्मणा स्पातेऽपि मृषा चरामसि प्रजेतान आङ्गिरसो दुरितात्मात्तुम्हासः यो न जीवोजनमृतो देवानामृतगर्भो ओसि स्वप्नां वरुणानि ते माता यमपितरारुण्णामासीत् विद्मते स्वप्नचरित्रं देवजामीनां पुत्रोऽसि यमस्य कराणः अन्ताकोऽसि मृत्युरासि तन्त्वा स्वप्नधा संविद्वसनस्वप्नदुष्टप्निया आत्मा हि यथा कलां तथा शफं च धर्णं सन्नयन्ति एवा दुष्टप्रियं सर्वं दुषते सन्नायामसि अग्निप्रातस्तवने पातस्मान् वै ईश्वानरो विष्णुरुद्विष्णुजम्भूः सरप्पावको द्रवेणे दधात्वा युष्मन्तस्तः भक्षास्याम विश्वे देवा मरुत इन्द्रो अस्मानस्मिन् द्वितीये सवानेन जुष्टुः आयुष्मन्तप्रियमेणां वदन्तो वयं देवानां सोमातो स्याम इदं तृतीयं सवानङ्कवेनामृतेन एजामसमैनायन्ताम् ते सौ धन्वना स्वाराणसानास्विष्टिन्नो अभिवस्यो नयन्तु श्येनो जगायत्र छन्दा अनुत्वाराभे स्वस्ति मा संवाहास्य यज्ञस्य स्वाहा रुभुरास जगच्छन्दा अनुत्वाराभे स्वस्ति मा संवाहास्य यज्ञस्य स्वाहा वृषा आसितृष्टच्छन्दा अनुत्वाराभे स्वस्ति मा संवाहास्य यज्ञस्य स्वाहा नहि ते अग्ने तन्वः क्रूरमानं समर्च्याः कपिर्बाभस्थितेजानं स्वं जरायुगौरीव मेष एव वेशञ्च विचोर्वत्ससे यदुत्तारद्रा उपारश्च खादातः श्रीकृष्णासुरोऽप्ससाप्सो अर्धयन्नं सोन्बाभस्ति हरे देभिरासभिः सुपर्णा वाचामक्रतोपतव्या खरे कृष्णा इशिरा आनर्तिषुः नियञ्च पारस्य निष्कृतिं पुरूरेतो ओजधरे सूर्यश्चिताः अतं दद्दुं मङ्खमाघुमस्विन अन्नं नहि ते अग्ने तन्वक्रूरमानं समर्च्याः कपिर्बाभस्थितेजानं स्वं जरायुगौरीव मेष एव वेशञ्च विचोर्वत्ससे यदुत्तारद्रा उपारश्च खादातः श्रीकृष्णासुरोऽप्ससाप्सो अर्धयन् अंसोन्बाभस्ति हरे देभिरासभिः सुपर्णा वाचामक्रतोपतव्या खरे कृष्णा इशिरा आनर्तिषुः नियञ्च पारस्य निष्कृतिं पुरूरेतो ओजधरे दूर्यश्चिताः हतं दर्दं च मङ्खमाघुमस्वेन छिन्नं जिरो अपि पृष्ठे श्रोणीतं जरा यवान्नेन दातपे रक्षितं मुखामधाभायङ्गणतं धान्याय तर्दहै पतङ्गहैजभ्यः उपक्वसां ब्रह्मैवासं स्थितं हविर्नादन्त इमान्यवानहिं सन्तो अपोदीत तद्दा आपते वघा आपते तृष्टा जम्भा आश्रोणोतमे य आरण्याव्यध्वरा एके जस्थव्यध्वरास्तान् सर्वान् जम्भयामसि वायोपूतपवित्रेण प्रत्यं सोमो अतिद्रुतः इन्द्रस्तेजस्सखा आपो अस्मान् मातरस्सोदयन्त् घृतेना नो घृतप्वः पुनन्तु विस्तम्भिरप्रवहन्ति देवी रुदजाभ्यस्तु चिरापूतजेमि यत्किञ्चेदं वारुणदेव्ये जनेभिद्रोहं मानुष्या आश्चरन्ति अजिच्चाचेत्तमधर्मा इयोऽभिमानस्तस्मादेनासो देवरीरुषः उत्सूर्यो ध्वजेति पुरो रक्षांसि निजोर्वन्ने आदित्यपर्वादेभ्यो विश्वदृष्टो अदृष्टः निगावो गोष्ठे आसदन्यमृगासो अवीक्षत न्योन्मयो नदीनाम्या आदृष्टा अलिप्सत आयुर्ददं विपश्चितं श्रुताङ्गण्वस्य वीरधम् आभारणं विश्वभेदजे मस्यादृष्टान्निसामयत् ज्योश्चाम इदं बृहन्दक्षिणया विपत्तु अनुस्वधा चेकितां सोमो अग्निर्वायुर्नः पादसविता भगश्च पुनः प्राणः पुनरात्मा नयतु पुनश्चक्षुः पुनरसुर्नयतु वैश्वानरो नो अदब्धस्तनोपा अन्तस्तिष्ठाति दुरितानि विश्वा संवर्चासापयासा तनोभिरगन्महिमना सा संतिवेन त्वष्टा नो अत्र वरे यकृणोत्तनो नो मारुष्टु तन्वो यद्विरिष्ट
ఈదాం తజ్జుజవత్తారమింద్రం శుంభాం జ్యేష్ఠాయే అస్య క్షత్రం శ్రియం మహీం వృష్టిరేవ వర్ధయాతృణం అస్మై క్షత్రమగ్నేరోమావస్మై ధారయిదం దయం ఇవం రాష్ట్రస్య అభివర్గే ఇవం రాష్ట్రస్య అభి క్రోణతం జజవత్తారం సబంధుశ్చాసా బంధుశ్చయో అస్మాం అభిదదాతి సర్వం తండన్ధయాసమే జామానాయ సన్వతే ఏ పంథానో బహవో దేవయానా అంతరాద్యావా పృథివీ సంచరంతే తేషామధ్యానం తమో వహాతి తస్మై మా దేవా పరే ధత్తేహ సర్వే గ్రీష్మో హేమంతస్థితేరో వసంతశరద్వర్షాస్థితేనో దధాత ఆనో గోటభుజతా ప్రజాయాం నివాస ఇద్వత్సరణే స్యామ ఇదావత్సరాయ పరివత్సరాయ సంవత్సరాయ గృణుత బృహన్నమాః తేషాం వయం సోమతో యజ్ఞయా నామపి భద్రే సౌమనసే స్యామ మానో దేవా అహిర్వధేత్సతోకాన్ సహ పూరుషాన్ సంజాతన్న విష్పారద్వ్యాత్తన్న సంజావన్నమో దేవ జనేభ్యాః నమోऽस्तु సదాయ నమస్తిరశ్చిరాజయే స్వజాయ బభ్రవే నమో నమో దేవ జనేభ్యాః సందేహన్మి దదా తతస్తమోతేహన్ వాహనో సందే జిహ్వయా జిహ్వాం తం భాస్నాః ఆస్యం ఇదమిద్వావో భేజమిదం రుద్రస్యాభేజం ఏనేకమేకా తేజనాం సదసల్యామపప్రపాత్ జాలాటే నాభిషంచత జాలాటేనోపాషంచత జాలాటముక్తం భేజం తేనానో మృణజీవతే సంజానో అమయశ్చ నోమాచాన కించనామామత్ క్షమారపో విశ్వన్నో అస్తు భేజం సర్వన్నో అస్తు భేజం ఇదమేంద్రో మఘవాన్ కృణోత్ ఇదం జావ పృథివీ ఉభే ఇమే ఇదం మా దేవస్సావిత కృణోత్ ప్రియోదాతుర్దక్షిణాయ ఇహస్యాం ఇథేంద్రోద్యావ పృథివ్యోర్షస్వాన్విధాప ఓటాధేటుపతిష్వప్స్వాन्तः ते क्रोणत दरजमायोरस्मै इदमेन्द्रो मघवान् कृणोतु इदं जावा पृथिवी उभे इमे इदं मा देवस्साविता क्रोणोतु प्रयोदातुर्दक्षिणाय इहस्याम् इथेन्द्रोद्याव पृथिव्योरसस्वान्विधापोटाधीषु यशस्वतेः एवा विश्वेषु देवेषु वजन्तर्वेषु एषदस्यामाम् यशा इन्द्रो यशा अग्निर्यशा सोमो अजायत यशा विश्वस्य भूतस्याहमस्मि यशस्नामः यशा विश्वस्य भूतस्याहमस्मि यशस्नामः अनडभ्यस्तं प्राथमं धेनुभ्यस्तमारन्धते अधेन वेवजासे शर्मा यच्छतिष्पदे शर्मा यच्छत्वोटाधिः सह देवीरारन्धते करत्पयस्वन्दं गोष्ठमा यक्ष्मा उदपूरुषान् विश्वरो सुभगा मच्छावादामि जीवलां सानो रुद्रस्यास्तां हेतुं दूरन्नायतु गोभ्याः अयमाय आचर्यमा परस्तात्प्रतीतस्तुपः अस्या इच्छन्नग्रवेपते पदजायामजानाये अश्रामदीयमर्यमन्नन्यासां समानञ्जते अङ्गोऽन्वर्यमन्नस्या अन्यास्तमानमायाते धाता आधार पृथिवीन् धाताद्यावतसौर्यं धातास्य अग्रवेपतं तथा आतुपृतकाम्यं मह्यमापो मधु मदेरायन्तां मह्यं सूरो अभरज्योतिषेकं मह्यं देवा उत विश्वेदभोजा मह्यं देवस्साविता अहं वेवेच पृथिवे मतद्यामहमृतोन्दाजनयं साप्ता साकम् अहं सत्यमनोतं यद्वदामि अहं सत्यमनोतं यद्वदां यहं देवीं परिवाचं दिशश्चाम् अहं जाजान पृथिवे मतद्यामहमृतोन्दाजनयं सप्तसिन्धून् अहं सत्यमनोतं यद्वदामि यो अग्निटोमावदूषे सखायाः वैश्वानरो रश्मिभिर्नपुनातु वात प्राणेनेजिरो नमोभिः जावा पृथिवी पयासा पयस्वते ऋतावारे यज्ञये एमा पुनीता बृहद्भिः सवितस्तु वैश्वानरो रश्मिभिर्मा पुनातु वात प्राणेनेजिरो नमोभिः जावा पृथिवी पयासा पयस्वते ऋतावारे यज्ञये एन पुनीता वैश्वानरें सुरदामाराबद्धं यस्याजास्तन्वो विदरुष्टाः तजा गणन्तसधमादेर्वयं चामपदायोर्हीणां
వైశ్వానరేం వర్చాస ఆరావద్దుం శుద్ధభవంతు సుజాయప్పాభకాః ఇహేడాయాదమాదం వదంతో జోక్పశ్యేమ సూర్యముచ్చరంతం ఎత్తే దేవీ నిరోతి ఎత్తే దేవీ నిరోధి రామబంధ దామగ్రీవా ఓం శ్రేయో వసీయ ఆయత్ సంభూతం భూతం చిత్రకేతు ప్రభానాభాన్ సంభానే జ్యోతిష్మాగుస్తేజస్వానాద పగ్గుస్తపన్న భితపన్నే రోచనో రోచమాన శోభన శోభమాన కళ్యాణ భూమిలో అలమేలు మంగ తల్లి
बभूवामृता सर्वर्धमानः सुजन्मा अदब्धा सुर्भ्राजामानो हे एव त्रुतो धर्तादाधारत्रीणि आयो धर्माणि प्रथमः ससादतो वपुं कृषे पुरोणि धाश्रयोनं प्रथम आविवेशायो वाच मनोदिताञ्चिकेताम् यस्ते शोकाय तन्वृन्दिरे चक्षरद्धिरण्यं शुचयो न स्वाहा अत्र आतथेते अमृता आरिणामास्मे वस्त्राणि विषएरायन्ताम् प्रयदेते प्रातरं पूर्व्यङ्गस्तदस्तद आतिष्ठन्तो अजुर्यं कविसृषस्या मातरा आरिहाणे जाम्ये धुर्यं पतिमेरा एथाम् तदोषुते महत्प्रोद्मन्नमः कविः काव्ये एनाकृणोमि यत्संयञ्च आवभियन्ता आवभिक्षामत्र आमहि रोधाजिक्रेवा वृधेते सप्तमर्यादा कवयस्तदक्षुस्तासा विदेका मभ्यं हरोगात् आयोरः स्तम्भ उपामस्य नीडे पठां विसर्गे धरुणे एषु तस्थौ उतामृता सर्वता येमि कृण्वन्नसूरात्मा तन्वाहास्तत्सुमद्गुः उत वा शक्रोरत्तं दधाच्योर्जया आभ यत्स चातेह विर्दाः उत पुत्रः पितरं क्षत्रमेडे ज्येष्ठं मर्यादामक्वयन् स्वस्तये पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरि विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ